न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञा न पुण्यं न पापं न सौख्यं न दुःखं न मन्त्रो न तीर्थो न वेदा न यज्ञा। अहं भोजनं नैव भोज्यं न भोक्ता। अहं भोजनं नैव भोज्यं न भोक्ता। चिदानन्दरूपः शिवोऽहं शिवोऽहम्।